उदवर्णदस्वर्चदार्चद प्रार्चद युवासुवास परिवीदागात्सवश्रेयान् भवति जायमानः पंधीरा सत्कवय उन्नयन्ति स्पादियो मनसा देवयन्तः प्रोक्षापरिशिच्य अमृतमस्तु अमृतोपस्थरणमदे देवश्चत्वासविदुः प्रसवे अश्विनोर्बाहुभ्याम् उष्णोस्ताभ्याम् माधवे देवश्चत्वासविदुः प्रसवे अश्विनोर्बाहुभ्याम् उष्णोस्ताभ्याम् माधवे मध्ये मध्ये पानीयं समर्पयामि मध्ये मध्ये पानीयं समर्पयामि उत्तरा भोजनं समर्पयामि श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमादोकशुभ्रू विभ्रमचक्षुषे चक्षुषेन् सर्वलोकानां वेङ्कटेशाय मङ्गलम् मानो हि गुंसेर्जातवेदो गामस्वं पुरुषं जगत् अभिप्रदज्ञागय श्रिया मा परिपादय ఏడుకొండలవాడ వెంకటరమణ గోవింద హర నమః పార్వతీపతయే హర హర మహాదేవ హర ఉదవర్ణదస్వర్చదార్చద ప్రార్చద युवासुवास परिवीदागात्सवश्रेयान् भवति जायमानः पंधीरा सत्कवय उन्नयन्ति स्पादियो मनसा देवयन्तः प्रोक्षापरिशिच्य अमृतमस्तु अमृतोपस्थरणमदे देवश्चत्वासविदुः प्रसवे अश्विनोर्बाहुभ्याम् उष्णोस्ताभ्याम् माधवे देवश्चत्वासविदुः प्रसवे अश्विनोर्बाहुभ्याम् उष्णोस्ताभ्याम् माधवे मध्ये मध्ये पानीयं समर्पयामि मध्ये मध्ये पानीयं समर्पयामि उत्तरा भोजनं समर्पयामि श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवास